अस्य श्रीमहाकालशनिस्तोत्रमन्त्रस्य पिप्पलाद ऋषिः, अनुष्टुप् छन्दः, शं बीजम्, आयसी शक्तिः, कालपुरुषाय ते कीलकम्, शनिग्रह प्रीत्यर्थे पाठे विनियोगः। अङ्गन्यासः। ॐ महोग्राय नमः। मूर्ध्नि ॐ वैवस्वताय नमः। मुखे ॐ मन्दगमनाय नमः। गले ॐ महाग्रहाय नमः। बाहुभ्याम् ॐ महाकालाय नमः। हृदये ॐ कृशतनवे नमः। गुह्ये ॐ गुडुचराय नमः। जानवे ॐ शनैश्चराय नमः। पादं दाभ्यां नमः। शं शनैश्चराय नमः। शं शनैश्चराय नमः। शं शनैश्चराय नमः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गी त्रिदण्डी शरचापहस्तः शम्भुं महाकालशनिपुरारिः जयत्वशेषासुरनाशकारी। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्पा कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। हर्तारं ग्रहदोषाणां फलानामधिकारिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसारं भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतानां सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगाः सर्वेण कालः कस्यचिद्वशः। तस्मात् त्वां कालपुरुष प्रणतोऽस्मि शनैश्चर। कालदेव जगत्सर्वं काल एव विलीयते। कालरूपः स्वयं शम्भुः कालात्मा ग्रहदेवता। चण्डीशो रुद्रढाकिन्यां क्रान्तश्चण्डीश उच्यते। उद्युदा कलितो नद्यां समारूढो रसाधिपः। चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः। क्षितजस्तामसी शोभी स्थिरात्मा विद्युदायुधः। नमन्तो मनुरित्येषा शनितुष्किरः शिवे। आद्यन्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः। तस्य मृत्युभयं नैव शतवर्षावधिप्रिये। शं शनैश्चराय नमः।